सभी को जय श्री राम, जय गणेश। आज आप गणपति दिव्य कवच स्त्रोत श्रवण करने जा रहे हैं। यह एक शक्तिशाली कवच स्त्रोत है। इस कवच को सुनने, पढ़ने या धारण करने से हर तरह की व्याधि, संकट और विघ्न दूर रहते हैं। शत्रु, प्रेत, तंत्र और नकारात्मक शक्तियां आपका कुछ भी नहीं बिगाड़ पाएंगी। गणेश भगवान का यह कवच हमने पूरे 7 बार श्रवण के लिए उपलब्ध कराया है। गणेश भगवान का ध्यान करें और कवच को पूरा श्रवण करें। हर दिशा, हर कोण से आपकी सुरक्षा होगी। हम बिना म्यूजिक के आपको मंत्र और स्त्रोत श्रवण कराने का प्रयास कर रहे हैं, जो कि आपने मांगा था। यदि आपको हमारे वीडियो पसंद आ रहे हैं और आपको कुछ लाभ देखने को मिल रहा है तो कृपया चैनल को सब्सक्राइब करें, वीडियो को एक लाइक और कमेंट जरूर करें ताकि हमारा मनोबल बना रहे। जय गणेश। सुनते रहिए दिव्य गणेश कवच। गणेश कवचम। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम। दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं दुरये तु दुबिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीड जिम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहरत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा कपिलो जाविकः पातु गजास्वाद विकटो बतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत् यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् ध्रुवं। कारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतदिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः। 21वारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च तेनाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेशकवचं। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम। दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुरये तु दुबिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीड डिम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा कपिलो जाविकः पातु गजास्वाद विकटो बतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत् यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ते नाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेशकवचं। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम। दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं दुरये तु दुबिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीडम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत। राक्षसानां राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा कपिलो जाविकः पातु गजास्वाद विकटो बतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत्। यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेत् यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतदिनानामेकविंशतिं तत्फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेद्देतत्त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ते नाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेशकवचं। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम। दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुरये तु दुभिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीडम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु वाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु। एकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरबेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा कपिलो जाविकः पातु गजास्वादविकटो बतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत् यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेद्देतत् त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च तेनाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरबेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेश कवचम गौर्युवाच हेसोति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं दुरये तु दुभिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीडम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतो वतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहरत राक्षसासुरबेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकः पातु गजास्वादविकटो वतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत् यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष सम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेद्देतत्त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च तेनाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरबेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेश कवचम गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं दुरये तु दुभिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीडम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन् शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा कपिलो जाविकः पातु गजास्वाद विकटो बतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत् यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष सम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेद्देतत्त्रिवारतः राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ते नाथ माण्डव्याय महर्षय मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। गणेश कवचम गौर्युवाच हेसोति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तम दैत्यनानाविधा दुष्टाः साधुदेव द्रुहः खलाः अतोष्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि ध्यायेत सिंहगतं विनायकममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं दुरये तु दुभिजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्त्वोष्टपल्लवौ जिह्वा पातु गणक्रीडम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु। मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणी आशा प्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। शरवाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यतिस्थानं धूम्रकेतुः सदावतु। अमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः। कौबेर्यो निधिपः पायादीशान्यामीशनन्दनः। दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहदाराः सुतान् सखीन्। शरवायुधधरः पौत्रान् मयूरेशो बतात् सदा। कपिलो जाविकः पातु गजास्वादविकटो बतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते तस्य वज्रसारतनुर्भवेत्। यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् ध्रुवं। मारणोच्चाटनाकर्ष सम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं। तत्फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद् दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेद्देतत्त्रिवारतः। राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुदगलाय च ते नाथ माण्डव्याय महर्षय। मह्यं शप्राय कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेताल दैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः।